वेदरसेनजा यस्या गृह्णो हविर्गृहे तमग्ने वर्धजात्वम् तस्मै सोमो अधिप्रवदयन् च ब्रह्माणस्पतिः सरस्वतिव्रतेषु ते दिव्येषु ते विधामासु जुषस्वाह विजमाहूतं प्रजान्ते विररास्वनः इदन्ते हविजं घृतवत्सरस्वती इदं विद्रोणान् हविरास्या अय्यते इमानीतौ धिता शन्तामानितेभिर्वयं मधुमन्तस्यामा शिवानुष्यन्तामा भवसुमृडीका सारस्वती माते युयोमसन्दृशाः ये त्रिशक्ताः पालयन्ति विश्वारूपाणि बिभ्रातः वाचस्पतिर्बला तेषां तन्वो अद्य दधातु मे पुनरेवाचस्पते देवेन मनसा सह वसोष्पते निरामयमय्येवास्तु मजिश्रुतम् इहैवाभिवितानूहे आर्त्रीवज्यजा वाचस्पतिर्नियच्छतु मय्येवास्तु मजिश्रुतम् उपाहूतो वाचस्पतिरुपास्मान् वाचस्पतिः वजताम् संश्रुतेनागमे महिमा श्रुतेन विराधिषि विद्माशरस्य पितरं पर्जन्यं भूरिधाजसं विद्मोऽश्वस्य मातरं पृथिवीं भूरिवर्पसं ज्यागे परिणो नमाश्मानन्तन्वं गृधे वेडुर्वरीयो रातीरपद्वेषां स्यागृधे वृक्षं यद्गावः परिषस्वदानादुष्पुरं शर्मर्चन्द्रयुगं गृधे श्रीपरमेश्वरार्पणमस्तु। ॐ भद्रं कर्णेभिः शृणुयामदेवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसस्तनोभिर्व्यासेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रावाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु वृषादश्वा मरुतः पृष्णे मातरः शुभञ्जावानो विदथेषु जग्मायः अग्निर्वामनावः सूरा चक्षसो विश्वे नो देवा अवसागामन्यः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं भक्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मदस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वजिलयमेष्यति सर्वं जगदिदं त्वजिप्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः वायुयोगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूर्भुवस्सुवरो गणादीं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुरसितं तारेण रुद्धम् एतत्तव मम स्वरूपम् ऋकारः पूर्वरूपम्
अकारो मध्यमरूपम् अनुस्वारश्च